जिस दिन सुबह में आप सूर्य देव का यह धन प्राप्ति मंत्र सुनेंगे, उसी दिन से सूर्य देव आपको करोड़पति बनाना शुरू कर देंगे। यानी सुबह की पहली किरण आपको भी करोड़पति बना देगा। भक्तों, शास्त्रों के अनुसार सूर्य देव केवल प्रकाश और जीवन के ही दाता नहीं, बल्कि वे धन, वैभव और समृद्धि के भी अधिपति हैं। सुबह की पहली किरण से मनुष्य का भाग्य बदल सकता है, और जब उस समय सूर्य देव का यह धनदायक मंत्र सुना जाए तो बीमारियां दूर हो जाती हैं, घर में माता लक्ष्मी का वास होता है और धन दौलत चारों दिशाओं से आपकी झोली में गिरने लगती है। भक्तों, क्योंकि यह कोई साधारण मंत्र नहीं है, बल्कि सूर्य देव का वह दिव्य एवं चमत्कारी मंत्र है जो आपके जीवन से गरीबी को हमेशा के लिए निकाल कर आपको अमीरी की दहलीज पर खड़ा कर सकता है। अगर आप आर्थिक तंगी से गुजर रहे हैं, कर्ज और गरीबी आपको हमेशा चिंतित करता रहता है, तो सुबह में चिंता से मुक्त होकर भगवान सूर्य देव का ध्यान करते हुए इस मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार सुने। सूर्य देव आपके जीवन को खुशहाल और करोड़पति बनाने वाली दिव्य ऊर्जा अभी से प्रदान करना शुरू कर देंगे। भक्तों, बस आप भगवान सूर्य पर भरोसा करके सच्चे मन और पूरी श्रद्धा से इस मंत्र उच्चारण पाठ को पूरा श्रवण करें। मित्रम ज्योतिरमिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिरमिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिरमिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिरमिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिरमिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिरमिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिरमिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा।
मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा।
मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा।
मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा।
मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा।
मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा।
मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्धया नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा।
मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा।
मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरम् यो जपेत श्रद्धा नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा।
मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुं दिवाकरं यो जपेत श्रद्ध्या नित्यं तस्य वित्तं प्रवर्धते आरोग्यं च महाशक्तिं यक्षते रविरुत्तमः कोटिसम्पत् समायुक्तं नमामि भानुमण्डलम्। ॐ श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा।
मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा। मित्रम ज्योतिर्मिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत् समायुक्तम नमामि भानुमण्डलम्। ओम श्रीं ह्रीं भानवे सर्वसमृद्ध्यै महाधनप्रदाय स्वाहा।
मित्रम ज्योतिरमिश्रम च लोकबन्धुम दिवाकरम यो जपेत श्रद्धा नित्यम तस्य वित्तम प्रवर्धते आरोग्यम च महाशक्तिम यक्षते रविरुत्तमः कोटि संपत समायुक्तम नमामि भानुमण्डलम। ओम श्रीं ह्रीं भानवे सर्व समृद्ध्यै महाधन प्रदाय स्वाहा। अगर आप जीवन भर अपार धन दौलत से परिपूर्ण रहना चाहते हैं तो आप सही कर्म करते रहें और 11 से 108 दिन तक नित्य दिन सुबह में इस मंत्र उच्चारण पाठ को पूरा जरूर सुनें। मंत्र को लाइक और वीडियो को शेयर करें, चैनल को सब्सक्राइब करें और इस दरबार की घंटी को एक बार जरूर बजाएं। सूर्य देव पर भरोसा रखें, आपका जीवन सूर्य देव हमेशा खुशहाल रखेंगे भक्तों।